ॐ श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणनां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान् शृण्वन् नूतिभिः सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीपते धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्य शानः यथन्नाथिरोहति यथा बाणस्य महिमा अथोऽध्यायागुश्च पुरुषः आदोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्त्वोदयेत् पुरुषः आदोऽस्येहात्मभात् पुनः ततो विश्वं विक्रामत् आशनानशने अभि तस्मात् विराडजायत विराजो अधिपुरुषः स जातो अत्यरिष्यथ पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञवदन्वतः वसन्तो अस्यासीदाज्यम् ग्रीष्महित्मः शरद्धविः सप्तास्यासन् परितयः त्रिसब्धः समिदः कृताः देवायत्यघ्यन्तन्वानाः अभत्नन् पुरुषं पशुं तैयज्ञं बर्हिषे प्रोक्षन् पुरुषं चादमकृतः तेन देवा अयजन्थ साध्या ऋषयश्च ये तस्मादिज्ञात् सर्वहुतः सम्भृतं प्रसदाध्यम् अशोकस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि सग्झुरे छन्दागुंसि सग्झुरे तस्मात् यदुस्तस्मान् जायत तस्मादस्माजायन्त एकेशोभयादतः गावो हजग्झुरे तस्माज्जाता जावयः यत्पुरुषं व्यततुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु काहूरुपादा उच्छयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरूतदस्य ह्यत्वैश्चः अभ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्यामासिदन्तरिक्षम् शेष्णोऽध्यौ समवर्तत अभ्यां भूमिर्दिशस्तोत्र आद तथा लोकागुम् अकल्पयन् एताहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदनि यदास्ते दाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशच्चतस्रजः त्वमेवं विद्वान्नमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानस्य चन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्बोध पृथिव्ये रस आच्छ विश्वकर्मणः समवर्ततादि
तस्य त्वष्टाभितद्रूपमेधे तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान्नं मृतैः भवते अन्यः पन्था विद्यते यनाय प्रजापतिश्चर्तिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरेर्च्छेनां पदमिच्छन्ति भेदसः यो देवेभ्यः दपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये वृषं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनुष्याणाम् अमुं मनुष्याणाम् सर्वं मनुष्याणाम् तत्संयोरावृणीमहे दातुं विद्याय दातुं यज्ञपतये दैवीर्वस्तिरस्तिनः तस्कर्माणुषेभ्यः ऊर्ध्वं दिगादुभेषदम् अन्नोऽस्तुद्धिपतेः तं चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वं नारायणं हरिम् विश्वमेवेदं पुरुषत्तद्विश्वोपजीवते विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतम् नारायणं महाग्नेहं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मेदुद्धं नारायणः परः नारायणपरो ध्याता ज्ञानं नारायणः परः यस्य किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविकं समर्थयन्तं विश्वशम्भुवम् अग्मघोषप्रतीकाशुकं हृदयं चाप्यसामहम् अधोनिश्चाविदस्याभ्यामुपरितिष्ठते बालबालाकुलं भाति विश्वस्यायतनं महत् सन्ततकं शिलाविष्टलं भक्त्याघोषसन्निभं तस्यान्ते सुशरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महालक्ष्मीर्विश्वार्चिर्विश्वतो भुजा सोऽघ्रमग्नुवसन्तिष्ठन्नाहारमधिरः कविः दिव्यगोर्धमदस्याहीरश्मयस्तस्य सन्तता सन्तावयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थिता नीलतोयतमध्यस्था विद्धुल्लेखे भवाश्वरः एवारशोकवत्तन्वे वीता वा आस्पत्तिणोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थिता स ब्रह्म स शिव स हरिसेन्द्र सोऽक्षरः परमश्वराढ हृदकं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ सहना भवतु सहनो भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ओम् गणपते नमोस्तुते महागणपते नमोस्तुते महागणपते नमोस्तुते महागणपते नमोस्तुते आखण्डवदन नमोस्तुते आखण्डवदन नमोस्तुते महागणपते नमोस्तुते
Thank you.
साई बोल नारायण हरि नारायण हरि नारायण वेद नारायण
समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा की।